भगवत्पादः न अवेदवित् मनुते इदं बृहन्तं सर्वानुः आत्मानं सांपराये इति तैत्तरीयश्रुतिः। तैत्तरीयश्रुतौ अवेदवत् यस्य वेदज्ञानं नास्ति तस्य ब्रह्मणः ज्ञानं न सम्भवति। न एषा तर्केण मतिः आपनेया प्रोक्ता अन्येनैव सुज्ञानाय श्रेष्ठा इति काटकश्रुतौ। काटकश्रुतौ एषा नाम भगवन्मतिः भगवद्ज्ञानं तर्केण न आपनेया। न एषा तर्केण मतिः आपनेया न आपनेया इत्यत्र द्वेधा अर्थः सम्भवति। न आनेया न आपनेया केवलतर्केण भगवतः मतिः न आनेतुं शक्यते, न शास्त्रेण आगता चेत् आपनेतुमपि न शक्यते। न एषा तर्केण मतिः आपनीया प्रोक्ता। प्रोक्ता अन्येनैव, तर्हि यदि तर्केण न ज्ञातुं प्रभवामः तर्हि कः उपायः? आगमः उपायः। आगमस्यापि अन्येनैव गुरुणा, अन्यो नाम विशिष्टगुरुणा। विशिष्टगुरुणा यदि उपदेशः क्रियते तदेव, न तु मुद्रितवेदपुस्तकवाचनेन पठनेन वा। नेन्द्रियाणि नानुमानं वेदाः एव एनं वेदयन्ति तस्मात् आहुः वेदाः इति पिप्पलादश्रुतिः। न चैतेषां वचनानामेव अप्रामाण्यम् अपौरुषेयत्वात् वेदस्य। तत्र सदागमैकविज्ञेयत्वाय ये यानि वचनानि उक्तानि तेषामेव अप्रामाण्यं इति जिज्ञासायां तत्र अपौरुषेयत्वात् प्रामाण्यम्। न च एतेषां वचनानामेव अप्रामाण्यम् अपौरुषेयत्वात् वेदस्य। इतिहासपुराणपञ्चमो वेदानां वेदः इति तद्गृहीतत्वाच्च। वेदस्य अपौरुषेयत्वं वेदानुसारी महाभारतादिनपि वेदानुसारित्वात् प्रामाण्यम्। अपौरुषेयवाक्यम् अवश्यम् अङ्गीकरणीयम्, यतोहि अपौरुषेयवाक्ये अनङ्गीकृते धर्माधर्मयोः ज्ञानं न स्यात्। धर्माधर्मज्ञानेनैव पुरुषार्थः भवति। पुरुषार्थरूपमोक्षरूपप्रयोजनाय धर्माधर्मज्ञानम् आवश्यकम्। धर्माधर्मज्ञानञ्च वेदेन सम्भवति, अपौरुषेय वेदेन सम्भवति। न च अपौरुषेयव वाक्यमेव नास्ति इति वाच्यं, तदभावे सर्वसमयाभिमतधर्माद्यसिद्धेः। वेदापौरुषेयत्वविषये सायणभाष्यभूमिकायां जैमिनीयसूत्रेषु अपि अपौरुषेयत्वविचारः प्रस्तुतः। तत्र दर्शितासु युक्तिषु केवलं प्रवर्तकपुरुषस्य अभावात् इत्यादि युक्तयः निरूपिताः, किन्तु प्रधाना युक्तिः नैव उक्ता। प्रधानयुक्तिस्तु धर्माधर्मज्ञानं। धर्माधर्मज्ञानं पौरुषेण वाक्येण न सम्भवति, अपौरुषेण वेदेनैव धर्माधर्मज्ञानमिति। यस्य तौ न अभिमतौ न असौ स्वामी, येन धर्माधर्मयोः नैव स्वीकारः क्रियते सः न समयी। समयप्रयोजनाभावात् न च तेन लोकोपकारः। धर्माद्यभावज्ञाने परस्परहिंसादिना अपकारस्यैव प्राप्तेः। धर्माधर्मज्ञानस्य आवश्यकता नास्ति, धर्माभावज्ञानेनैव वयं विचारयामः इति चेत् धर्माभावज्ञानेन हिंसादिना अपकार एव भविष्यति। न च पौरुषेण वाक्येन तत्सिद्धिः अज्ञानविप्रलम्भ्योः प्राप्तेः। धर्माधर्मयोः सिद्धिः पौरुषेण वाक्येन न सम्भवति, अपौरुषेयवाक्येनैव सम्भवति। न च पौरुषेण वाक्येन तत्सिद्धिः
अज्ञान विपुलभ्यो प्राप्ति है न च तदतत्वेन सर्वज्ञः कल्पेत अन्यत्र दृष्टस्य सर्वज्ञत्वस्य कल्पनं तस्य अव्यपलम्बकत्वकल्पनं तस्य तत्कृतत्वकल्पनं चेति कल्पनागो प्राप्तिः। धर्माधर्मसिद्धार्थम् अपौरुषेयवेदस्यैव को नियमः सर्वज्ञः कल्प्यते सर्वज्ञवचनेन धर्माधर्मज्ञानं भवति चेत् सर्वज्ञः कल्पनीयः तस्य वचनस्य प्रामाण्यं कल्पनीयम् इति कल्पनागौरवम् इति अपौरुषे वाक्याङ्गीकारेण किञ्चित् कल्प्यम् अपौरुषेयत्वञ्च स्वत एव सिद्धं वेदकर्तुः अप्रसिद्धे वेदकर्ता कः इति प्रसिद्धिरेव नास्ति अप्रसिद्धौ तत्कर्तुः तत्कल्पने कल्पनागौरवम् अप्रसिद्धत्वेपि अस्माभिः कल्प्यते इति चेत् कल्पनागौरवम् अकल्पने च अकर्तृत्वं सिद्धमेव न च स्वयं प्रतिभातवेदैः दृष्टम् अवेदवाक्यं भवति परम्पराशुद्धवेदवाक्यानुसारित्वात् वेददृष्टॄणां उक्तगुणवत्वात् द्विविशल्लक्षणतो अनुनः तपस्वी बहुवेदवित् वेद इत्येव यं पश्येत् स्ववेदो ज्ञानदर्शनात् तत्र वेदाः ऋषिभिः न विरचिताः केवलं दृष्टाः वेददर्शनस्य योग्यता का इति चेत् वेददर्शनस्य योग्यता अत्र निरूपिता विंशल्लक्षणतो अनुनः तपस्वी बहुवेदवित् वेद इत्येव यं पश्येत् स वेदो ज्ञानदर्शनात् प्रामाण्यञ्च सतैव न केवलं वेदप्रामाण्यं सुतः किन्तु ज्ञानमात्रप्रामाण्यं सुतः प्रामाण्यसुतस्तु